अयि भो प्रियश्रोतारः सर्वेभ्यो नमो नमः। आशासे भवन्तः सर्वे कुशलिनः स्युः। अद्य अस्मिन् पाठ्यक्रमे वयं सर्वे वेदविषयम् अधिकृत्य काञ्चन महत्त्वपूर्णविषयान् संस्कृतभाषायां ज्ञास्यामः। यथा किं नाम वेदः, के च ते, पौरुषेयः अपौरुषेयो वा, व्यासशिष्याः, उपवेदाः इत्यादयः। कोशानुसारं विज्ञानार्थक धातोः घञ् प्रत्ययकृते सति वेदशब्दः निष्पन्नो भवति। वेद्यन्ते धर्मादयः पुरुषार्थाः यैः ते वेदाः। वेदोऽखिलो धर्ममूलम्। वेदः अनन्तज्ञानचक्रस्य निधिभूतो विराजते। वेदः सर्वज्ञानमयो हि सः। वेदः चक्षुः सनातनम्। इत्येवं प्रकारेण शयनाचार्येण अपि निगदितम्। इष्टप्राप्त्यनिष्टपरिहारयोः अलौकिकमुपायं यो वेदयति सः वेदः। अनेन प्रकारेण विविधैः आचार्यैः वेदविषये निगदितम्। अस्मिन् भूमण्डले समुपलब्धेषु प्राचीनतमग्रन्थेषु वेद एव सर्वेभ्यः प्राचीनतम इति सर्वैः स्वीक्रियते। संस्कृतवाङ्मये संस्कृतसाहित्ये च वेदानां स्थानं सर्वोपरि वर्तते। स्मृतिमूलकत्वात् वेदस्तु धर्मनिरूपणे स्वतन्त्रभावेन प्रमाणम्। ऋग्यजुसामथर्वाख्याः चत्वारो वेदाः भवन्ति। चतस्रसंहिता, ऋक्संहिता, यजुः संहिता, सामः संहिता, अथर्वसंहिता च। ऋक् संहितायां स्तुतिपरकमन्त्राणां, यजुः संहितायां याजकीयमन्त्राणां, सामसंहितायां गायनपरकमन्त्राणाम्, अथ च अथर्वसंहितायां विविधविघ्नविनाशकानाम् अभिचारकमन्त्राणां संग्रहः विद्यते। चतुर्षु वेदेषु चत्वारो उपवेदाः भवन्ति। यथा ऋग्वेदस्य आयुर्वेदः, यजुर्वेदस्य धनुर्वेदः, सामवेदस्य गान्धर्ववेदः, अथर्ववेदस्य स्थापत्यवेद एव। उक्तेषु चतुर्षु वेदेषु चत्वार ऋत्विजः अपि भवन्ति। यथा ऋग्वेदस्य होता, यजुर्वेदस्य अध्वर्युः, सामवेदस्य उद्गाता, अथर्ववेदस्य ब्रह्मा इति। पुनश्च व्यासशिष्येषु ऋग्वेदस्य पैलः, सामवेदस्य जैमिनिः व्यासशिष्यः, यजुर्वेदस्य वैशम्पायनः, अथर्ववेदस्य च सुमन्तुः व्यासशिष्याः इति चत्वार सन्ति। एवमेव संहिता, ब्राह्मण, आरण्यक, उपनिषदभिप्रायेण चतुर्विभागाः वेदस्य वर्तन्ते। पुनश्च पौरुषेय अपौरुषेय इति कथनेन
ऋषयः मन्त्रद्रष्टारः, अतः वेदः अपौरुषेयः इति। अनेन प्रकारेण संक्षिप्ततया वेदस्य परिचयः मया उक्तं। नमो नमः।